ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु तद्धितप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य छयद्विधिप्रकरणं गतप्रकरणम् अस्माकं क्रमे सम्पन्नम्। तस्य छयद्विधिप्रकरणस्य पञ्चमः पाठः, अन्तिमश्च पाठः, गतपाठः अस्माकं प्रवृत्तः। तत्र सर्वादौ अस्माभिः सूत्रं पठितं ऋषभोपानहोः ञः इति। तत्र तदर्थं विकृतेः प्रकृतौ इत्यस्य अर्थस्य अनुवृत्तौ अथवा अर्थस्य क्षेत्रे इदम् अस्माभिः पठितम्। ऋषभ उपानः इत्यनयोः तत्र ऋषभशब्दः यः वर्तते, उपानः च यः शब्दः वर्तते, तस्मात् शब्दात् तादर्थ्यचतुर्थ्यन्तात् प्रकृतवाच्यायां ञ इति प्रत्ययः स्यात् इति तस्य अर्थः अस्माभिः पठितः। समीचीनम्। छस्य अपवादः सः भवति। आर्षभ्यः वत्सः औपानह्यो मञ्जः इति तत्र पठितं। पुनः पूर्वविप्रतिषेधेन चर्मण्यर्थे अपि अत्र प्रत्ययः भवति। उपानः इति शब्दात् य इति प्रत्ययः भवति। औपानह्यं चर्म इत्यपि उपयुज्यते। तदनन्तरं चर्मणो इति सूत्रम् अस्माभिः पठितं। चर्मणः या विकृतिः तद्वाचकात् ऐं स्यात् वर्ध्यै इदं वार्ध्रं चर्म इति उदाहरणं तत्र पठितं। वारत्रं चर्म इति च उदाहरणान्तरं पठितं। तदनन्तरं तदस्य तदस्मिन् स्यादिति इति सूत्रं पठितं। तत् अस्य स्यात् तत् अस्मिन् स्यात् इति अर्थे तत्रापि स्यात् इति सम्भावनायां लिङ् इत्यपि पठितं। तत्र उदाहरणानि दृष्टानि। प्राकारः आसाम् इष्टकानां स्यात् इति प्राकारीयाः इष्टकाः इति। तदनन्तरं प्रासादीयं दारु। ततः प्राकारः अस्मिन् स्यात् इति प्राकारीयो देशः इत्यपि उदाहरणं तत्र दृष्टम्। तत्र विशेषोऽपि दृष्टः। इति शब्दः लौकिकीं विवक्षामनुसारयति। तेन प्रासादो देवदत्तस्य स्यात् इत्यत्र न इति अर्थः दृष्टः। ततः परिखाशब्दात् तु ढञ् प्रत्ययः छस्य अपवादभूतः भवति इति कृत्वा परिखाया ढञ् इति सूत्रं तत्र पठितं। यतः पारिखेयी भूमिः इति प्रयोगः तत्र अपेक्षितः इति कृत्वा। ततः अयमपि विशेषः तत्र दृष्टः यत् छयतोः अधिकारः एतावत्पर्यन्त एव भवति। यतः इतः अग्रे तस्य अपवादाः उपस्थिताः भविष्यन्ति इति कृत्वा इतः अग्रे छयतोः अधिकारः न भवति इति। तत्र तु लाघवदृष्ट्या तेन क्रीतं नाम प्राक्रीताच्छः इत्युक्तम्। समीचीनम्। इदानीम् अस्माभिः गतपाठे एतावानेव विशेषः पठितः। अयञ्च गतपाठस्य पञ्चमः छयद्विधिप्रकरणस्य पञ्चमः अन्तिमश्च पाठः आसीत्। अधुना वयम् अग्रिमं प्रकरणं प्रविशन्तः स्मः। अग्रिमं प्रकरणं वर्तते, कथयति तत्र ग्रन्थकारः, अथ तद्धितेषु आर्ह्यप्रकरणम् इत्युच्यते। तत्र अस्य प्रकरणस्य नामान्तरं ठञधिकारप्रकरणम् इत्यपि भवति। समीचीनं। तर्हि भवन्तः क्रमेण स्मर्तुं शक्नुवन्ति। अत्र प्रथमः उत्सर्गः पठितः अस्माभिः प्राग्दीव्यतोण् अण् इति। द्वितीयः उत्सर्गः अस्माभिः पठितः प्राग्वहते ष्ठक् ठक् इति। एवं खलु। तृतीयः
उत्सर्गः अस्माभिः पठितः। तत्र यदधिकारे प्राग् दीव्यतोण नैव यदधिकारे नाम यत् प्रत्ययस्य अधिकारारम्भे तत्र प्रत्ययः खलु पठितः। कः सः? यत् प्रत्ययः केन अधिक्रियते स्म? आं प्राग् दीव्यतो प्राग्हिताद्यत् इति, एवं खलु? तर्हि तदेव पुनः वदामि। प्रथमः प्राग्दीव्यतोण इति अणधिकारः, द्वितीयः प्राग्वहतेष्ठक् इति ठगधिकारः द्वितीयः, तृतीयः प्राग्हिताद्यत् इति यदधिकारः, प्राक् एवं त्रयः जातः खलु। चतुर्थः तत्र प्राक्रीताच्छः छाधिकारः। इदानीं तत्र ठञधिकारः आरब्धः भवति। पञ्चमः अयम् उत्सर्गः भवति, एवं खलु। आदौ अण्, तदनन्तरं ठक्, तदनन्तरं यत्, तदनन्तरं छ, तदनन्तरम् अधुना ठञ्। सः क्रमः बुद्धौ स्मर्तव्यः। यतोहि एते पञ्चस्तम्भाः तत्र भवन्ति, ये तद्धितेषु महोत्सर्गरूपेण सङ्कीर्त्यन्ते। समीचीनम्। अस्तु, तर्हि तत्र उच्यते किम्? अथ तद्धितेषु आर्हीयप्रकरणम् इति अस्य नाम कुतः वर्तते इति चेत्, तद् आर्हादगोपुच्छसंख्यापरिमाणात् ठक् इति अग्रिमं यत् सूत्रं वर्तते तस्य सूत्रस्य पठनानन्तरं ज्ञास्यते। तत्र वस्तुतः अर्हात् इत्युच्यते, नाम तदर्हति इति एकं सूत्रम् अग्रे पठिष्यते। पञ्चमाध्यायस्य प्रथमपादस्य 63तमं सूत्रं। तत्सूत्रं यावत् अयं ठञधिकारः भवति। न, ठञधिकारः तु यद्यपि भिन्नः, तेन तुल्यमिति वक्ष्यते, परन्तु तत्र अर्हार्थः नाम तदेव तदर्हति इति सूत्रात् पूर्वं भवति। अतः अस्य प्रकरणस्य आर्हीयप्रकरणमित्यपि नामान्तरं वर्तते। तच्च विस्तरेण चर्चा अस्माभिः आर्हादगोपुच्छ इति अग्रिमसूत्रपठनसमये करिष्यते। ठञधिकारप्रकरणम् इत्यपि अस्य प्रकरणस्य नाम भवति इति कृत्वा वयं तत्र ठञ इति उत्सर्गः यः अत्र वर्तते तस्य उत्सर्गस्य विधायकस्य सूत्रस्य पठनम् अत्र सर्वादौ कुर्मः। परन्तु इदमपि स्मर्तव्यं यत् अयं प्रथमः पाठः अधुना आरब्धः भवति आर्हीयप्रकरणस्य अथवा ठञधिकारप्रकरणस्य। समीचीनम्। एवं तर्हि तत्र कथयति व्याख्यातारं पश्यन्तु। अथ आर्हीयाः सूत्रं च ददाति। प्राग्वतेः मूले पश्यन्तु, प्राग्वतेष्ठञ् इति सूत्रे त्रीणि पदानि भवन्ति। प्राक् इति अव्ययपदं भवति, वतेः इति पञ्चम्यन्तं, वत् इत्यस्य पञ्चमीविभक्तेः एकवचनान्तं भवति, ठञ् इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। त्रिपदात्मकमिदं सूत्रं भवति। समीचीनम्। व्याख्याता कथयति, वतिशब्दः तद्धितसूत्रपरः, तदाह तेन तुल्यमिति मूले पश्यन्तु। तेन तुल्यं तच्च सूत्रं समग्रं कथं भवति चेत्, तेन तुल्यं क्रिया चेद्वतिः इति। तच्च सूत्रं क्व भवति चेत्, अस्मिन्नेव पादे नाम पञ्चमाध्यायस्य प्रथमपादस्य तत्र पञ्चदशोत्तरशततमं सूत्रमिदं भवति। किं? प्राग्वतेष्ठञ् इति। तत्र उक्तमेव यथा तद्घटितसूत्रपरः तदाह तेन तुल्यं, नाम तेन तुल्यम् अग्रे पश्यन्तु। तत्र मूले पश्यन्तु, तेन तुल्यम्
इति वतिं वक्ष्यति। ततः प्राग् ठञदिः क्रियते। नाम 18 सूत्रमस्ति इदं किं प्राग्वतेष्ठिन् एवं खलु। तेन तुल्यं क्रिया चेद्वतिः इति तत्र उक्तमेव खलु 15-शततमं सूत्रं भवति एवं खलु। अर्थात् इतः अग्रे 97 सूत्राणि भवन्ति येषु सूत्रेषु तत्र ठञः अधिकारः भवति। नाम अयम् औत्सर्गिकः ठञ् अनुवृत्तः भवति इति। समीचीनं। कथयति व्याख्यातः तेन तुल्यम् इत्यतः प्राक् येषु सूत्रेषु अर्थाः एव निर्दिश्यन्ते। नाम अर्थानामेव केवलानां निर्देशः क्रियते, न तु प्रत्ययाः। परन्तु प्रत्ययाः न निर्दिश्यन्ते एवं खलु। तत्र ठञ् इति उपतिष्ठते इति यावत् सम्यक् तत्र ठञ् इति प्रत्ययः आगत्य उपस्थितः भवति। यथा अस्माभिः व्यवस्था पूर्वेषां चतुर्णाम् उत्सर्गाणां विषये पठिता, तद्वद् अस्यापि व्यवस्था वर्तते। यत्र प्रत्ययविशेषः नोक्तः तत्र अयं ठञ् आगत्य उपस्थितः भविष्यति। यत्र प्रत्ययविशेषः उक्तः तत्र अस्य ठञः बाधो भविष्यति विशेषेण प्रत्ययेन। सम्यक् इति एतावान् विशेषः अत्र सूत्रे वर्तते। किञ्च अत्र तदेव इतः अग्रे सूत्रेषु अयम् उत्सर्गः ठञ् प्राग्वतेष्ठञ् इत्यनेन यः उक्तः, अपि च तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येते अपि अधिकाराः यथा पूर्वम् अग्रे गच्छन्तः भविष्यन्ति। सम्यक्। तत्र एतावदुक्त्वा ततः सूत्रान्तरम् आरभ्यते। साक्षात् अग्रिममेव सूत्रं भवति अष्टाध्याय्यामपि। तच्च सूत्रम् एवं भवति। आर्हादगोपुच्छसङ्ख्यापरिमाणाट्ठक् इति। तत्र आर्हादगोपुच्छसङ्ख्यापरिमाणात् नैव, तत्र आर्हात् तत्रापि वस्तुतः पदद्वयं प्रथमं पदमत्र आ इत्येव वर्तते। केवलम् आ इति तत् अव्ययरूपम् आङ् इति भवति वस्तुतः। सः ङकारस्य इति संज्ञा भवति, आ इति अवशिष्यते। आ सम्यक्। द्वितीयं पदं भवति अर्हात् इति। अर्हात् इति अर्ह इत्यस्य पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। तृतीयं पदं भवति अत्र गोपुच्छसङ्ख्यापरिमाणात्। आर्हाद् नैव, अगोपुच्छसङ्ख्यापरिमाणात् इति भवति तृतीयं पदं। सम्यक्। पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तम् इदं पदं भवति। सम्यक्। ततः ठक् इति अग्रिमं पदं भवति। तर्हि आहत्य ठक् इति प्रथमान्तं। तर्हि आहत्य कति पदानि अत्र? आ, अर्हात्, अगोपुच्छसङ्ख्यापरिमाणात् ठक् इति 4 पदानि अस्मिन् सूत्रे भवन्ति। समीचीनं। तत्र अग्रे उच्यते। नाम अत्र आदौ किं किम् अनुवर्तते तत् पश्यामः। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च, एतावत् सर्वम् अनुवर्तते। अत्र विग्रहः कर्तव्यः। अगोपुच्छसङ्ख्यापरिमाणात् एतस्य विग्रहं कुर्मः। गोपुच्छञ्च सङ्ख्या च परिमाणञ्च, एवं खलु। गोपुच्छसङ्ख्यापरिमाणं समाहारद्वन्द्वः भवति। न गोपुच्छसङ्ख्यापरिमाणम्, अगोपुच्छसङ्ख्यापरिमाणम्। अत्र नञ् तत्पुरुषसमासो भवति। तस्मात् अगोपुच्छसङ्ख्यापरिमाणात्
एवं किल। व्याख्याता कथयति पश्यन्तु। तदर्हति इति सूत्रगते अर्हति शब्दे एकदेशानुकरणम् अर्ह इति। एवं खलु। तदर्हति इत्यस्मिन् सूत्रे अर्हति इति पठितं। तस्य एकदेशः कः? अर्ह। तस्य अनुकरणम् अत्र कृतं वर्तते। क्व? अर्हात्। अर्हात्। समीचीनम्। एवं खलु। तर्हि तत्र अग्रे अग्रे कथयति तच्च तद्धितसूत्रपरं किं तदर्हति। अग्रे पठिष्यते। तद्धित तच्च तद्घटितसूत्रपरं मया दुष्टं पठितं, पुनः पठामि। तच्च तद्घटितसूत्रपदं तद्घटितसूत्रपरं नाम तस्मिन् सूत्रे तद् घटितं भवति, तस्मिन् सूत्रे तद् वर्तते इति भावः। तस्य एकदेशः कः? अर्ह इति। अग्रे उच्यते आङ् अभिव्याप्तौ व्याख्यानात् मर्यादा अपि च अभिविधिः इति अर्थद्वयम् अपि भवति खलु। अन्येपि अर्थाः भवन्ति। ईषदर्थे क्रियायोगे मर्यादा विविधौ च यः एतमादङ्गितं विद्यात् वाक्यसमरणयोर्ङित् इति खलु उच्यते। अतः अत्र तु आङ् यः वर्तते सः अभिव्याप्तौ वर्तते, अर्थात् तदर्हति इति सूत्रमपि अभिव्याप्य उपतिष्ठते। मर्यादा तेन विना, अभिविधिः तेन सह इति च वयं ग्रन्थारम्भात् शृण्वन्तः स्मः। नाम तत्तत् प्रकरणे शृण्वन्तः आगताः स्मः एतावता। अतः जानीमः मर्यादा नाम का, अभिविधिश्च नाम कः इति। तदाह तदर्हति इति मूले पश्यन्तु। तदर्हति इत्येतत् अभिव्याप्य नाम तत्सूत्रमपि तत्र अन्तर्भवति। ठञधिकारमध्ये अग्रे अग्रे कथयति इत्येतद् अभिव्याप्य इत्यस्य अर्थम् आदौ व्याख्याता कथयन्नस्ति। इदम् अपि सूत्रं प्रत्ययविशेष अश्रवणे उपतिष्ठते इति। नाम अनेन सूत्रेणापि प्रत्ययविशेषः न विधीयते। अतः प्रत्ययविशेषस्य अश्रवणे तत्र इदमपि सूत्रं तत्र अस्मिन् अधिकारे उपस्थितं भवति इति। एवं खलु। तर्हि अग्रे मूले पश्यन्तु। आदौ सूत्रार्थमेव पश्यामः। तदर्हति इत्येतद् अभिव्याप्य ठञधिकारमध्ये, ठञः अधिकारः तु ततोपि अग्रे गच्छति खलु। तदर्हति इति सूत्रं तु अस्मिन् पादे 63तमं सूत्रं वर्तते। ठञधिकारः प्राग्वतेष्ठञ् इत्यतः क्व यावत् गच्छति तेन तुल्यं क्रिया चेद्वतिः तत्तु 15-शततमं सूत्रं वर्तते। एवं खलु। अतः तत्र उच्यते ठञधिकारमध्ये ठञोपवादष्ठगधिक्रियते। नाम ठञः अपवादः यः ठक् सः अधिक्रियते, नाम तस्य अधिकारः वर्तते तावत्पर्यन्तं। तदर्हति इति सूत्रं यावत् कथयति अधिक्रियते, कथयति गोपुच्छादीन् वर्जयित्वा इति। तत्र गोपुच्छशब्दः संख्याशब्दः परिमाणवाचकश्च शब्दः। गोपुच्छशब्दः संख्यावाचकः शब्दः, परिमाणवाचकश्च शब्दः यः अग्रे अस्मिन् अधिकारे आगमिष्यति तेषां सम्बन्धे तत्र ठक् प्रत्ययः न भविष्यति, अथवा तद्वाचकेभ्यः ठक् प्रत्ययः तत्र न भविष्यति इति उच्यते। एवं खलु इति सूत्रार्थः। अग्रे किञ्चित् व्याख्यात्रा केचन विशेषाः उच्यमानाः वर्तन्ते, तानपि पश्यामः। इदमपि सूत्रं प्रत्ययविशेषाश्रवणे उपतिष्ठते इत्युक्तं। ततः अग्रे किं कथयति पश्यन्तु। अत्र संख्यापरिमाणयोः पृथग्ग्रहणात् संख्यानपरिमाणं नाम येषां निषेधः उक्तः खलु अगोपुच्छसंख्यापरिमाणात् इति। नाम तदर्हति इत्यतः पूर्वं
ठञः अपवादः ठक् अधिक्रियते इत्यतः आरभ्य, परन्तु तत्रापि गोपुच्छसङ्ख्यापरिमाणवाचकाः ये शब्दाः वर्तन्ते, गोपुच्छ शब्दः अथवा संख्यावाचकः शब्दः, परिमाणवाचकः च शब्दः, तेभ्यः अयम् अपवादः ठक् न, तेभ्यस्तु ठञ् एव। एवं खलु। ठक् ठयोः च स्वरे एव विशेषः भवति। यत्र ठञ् सति तत्र इञित् स्वरः प्रवर्तते, ठकि सति तस्य अवकाशः न भवति, तावानेव भेदः। रूपे, निष्पन्ने रूपे तु तथा भेदो न भवति। समीचीनम्। आं, तर्हि किं कथयति? अत्र सङ्ख्यापरिमाणयोः पृथग्ग्रहणात् सङ्ख्यानपरिमाणम् इति। एवं खलु। नाम सङ्ख्यापि परिमाणं भवेत् इति आक्षिप्यते, अतः परिमाणविशेष एव सः इति केनचित् उच्येत, परन्तु तथा नास्ति। अत्र सङ्ख्या नाम सङ्ख्या, परिमाणं नाम परिमाणम्, अनयोः कश्चन भेदः वर्तते। सङ्ख्या अत्र परिमाणकोटौ न परिगण्यते इति। तथा च वार्तिकम्, अत्र वार्तिकं कथयति, प्रायः श्लोकवार्तिकं। किम्? ऊर्ध्वमानं किलोमानं परिमाणं तु सर्वतः, आयामस्तु प्रमाणं स्यात् सङ्ख्या बाह्या तु सर्वतः इति। अस्मिन् श्लोकवार्तिके उक्तं वर्तते, नाम परिमाणसङ्ख्ययोः भेदः उक्तः वर्तते। ऊर्ध्वमानं किलोमानं, ऊर्ध्वमानं किल उन्मानं, परिमाणं तु सर्वतः। नाम अस्य ऊर्ध्वत्वं कियद् वर्तते, अस्य उन्मानत्वं कियद् वर्तते, एतादृशपरिमाणं तु सर्वतः अपि, सर्वतः तस्य आकारग्रहणं यत् क्रियते तत् परिमाणकोटौ अन्तर्भवति इति। आयामस्तु प्रमाणं स्यात्, आयामः नाम दैर्घ्यं यदुच्यते तत् प्रमाणम् इति भवति। सङ्ख्या बाह्या तु सर्वतः, नाम एतेषाम् अपेक्षया यः भिन्नार्थं भजते अथवा बाह्यार्थं भजते सा सङ्ख्या भवति इति भेदः परिमाणसङ्ख्ययोः भवति। संख्यासु च अयं भेदः भवति इति अग्रे कथयति। इतोपि सूक्ष्मतया भेदं प्रकटयन्नस्ति। नाम परिमाणः कथं ज्ञातुं, परिमाणत्वं कथं ज्ञातुं शक्यते, प्रमाणत्वं कथं ज्ञातुं शक्यते, अथवा सङ्ख्यात्वं कथं ज्ञातुं शक्यते, तत्सर्वं कथयन्नस्ति। कथयति, तुलायाम् आरोप्य द्रव्यगुरुत्वं येन परिच्छिद्यते तत् उन्मानं गुञ्जामाशनिष्कसुवर्णपलादि। एवं खलु। तुला ज्ञायते खलु। तुलायाम् आरोप्य नाम तत्र संस्थाप्य द्रव्यगुरुत्वं नाम द्रव्यस्य गुरुत्वं नाम कियान् भारः वर्तते इति येन परिच्छिद्यते, येन तस्य नाम परिमाणं स्वीक्रियते, तत् उन्मानं, तद् सः उन्मानविशेषः गुञ्जामाशनिष्कसुवर्णादि। गुञ्जा अथवा माषः अथवा निष्कम् अथवा सुवर्णम्, एते सर्वे धातवः वर्तन्ते। एवं खलु। एतैः केषाञ्चन कस्यचित् द्रव्यविशेषस्य तत्र परिमाणं क्रियते इति। अग्रे कथयति, येन काष्ठादिनिर्मितेन आयतविस्तृतोच्छ्रितेन, नाम काष्ठादिनिर्मितेन आयतविस्तृतोच्छ्रितेन पात्रविशेषेण, एवं खलु, व्रीह्यादिपरिच्छिद्यते पात्रगतायाम् अविस्तारोच्छ्रायैः तत्परिमाणं प्रस्थादि। तर्हि इदं प्रस्थादि, तर्हि गतपङ्क्तौ किम् उक्तम्? उन्मानं। गतपङ्क्तौ उन्मानम् उक्तम्। उन्मानमपि तत्र तन्नाम तदेव, तुलायाम् आरोप्य कस्यचित् द्रव्यविशेषस्य परिच्छेदकत्वं येन माध्यमेन क्रियते सः माध्यमः उन्मानमाध्यमः इत्युच्यते, अथवा उन्मानम् इत्युच्यते।
इदानीं परिमाणविषये उच्यमानं वर्तते। येन काष्ठादिनिर्मितेन आयतविस्तृतोच्छ्रितेन काष्ठेन तद् निर्मितं भवति। विस्तृतोच्छ्रितेन नाम आयतञ्च विस्तृतोच्छ्रितञ्च नाम आयताकारः तस्य भवति, अपि च तस्य विस्तृतोच्छ्रितत्वं च तत्र भवति इति प्रायः अर्थः स्यात्। तत्र इतोपि गभीरः अर्थः तु एते परिमाण नाम अस्मिन् विषये तत्र किं विवक्ष्यते एतैः शब्दैः इति एतदर्थं तु सद्यः अत्र कोशः अपि द्रष्टव्यः स्यात्। नाम पात्रविशेषस्य विषये उच्यमानं वर्तते। तदेव अग्रे कथयन् पात्रविशेषेण व्रीह्यादिपरिच्छिद्यते, यथा द्रोणः भवति। तेन एकस्मिन् द्रोणे यावान् व्रीहिः आगच्छति तस्य व्रीहेः कृते वयं कथयामः एकः द्रोणो व्रीहिः, द्विद्रोणः व्रीहिः, एवं रीत्या व्यवहरामः। परिच्छिद्यते पात्रगत आयामविस्तृतोच्छ्रायैः नाम पात्रगत आयामः यः वर्तते, पात्रगत विस्तारोच्छ्रायैः नाम तस्य दैर्घ्यं कियद् वर्तते, वैशाल्यं कियद् वर्तते इत्यादि पात्रगतः यः उच्छ्रायः वर्तते अथवा तस्य आयामः वर्तते, विस्तारः वर्तते, तैः विस्तारैः येषां व्रीह्यादीनां पदार्थानां परिमाणग्रहणं क्रियते तद् परिमाणम् इत्युच्यते। तत् किं प्रस्थादिः, आदिशब्देन द्रोणः अपि तत्र अवगन्तव्यः। किमपि नास्ति अस्यां पङ्क्तौ परिमाणं किं भवति इति, परिमाणवाचकाः शब्दाः के भवन्ति इति ज्ञाप्यमानं वर्तते, तावदेव। अग्रे कथयति आयामः दैर्घ्यं येन परिच्छिद्यते तत्प्रमाणम् अरत्निप्रदेशादि। आयामः अर्थात् दैर्घ्यम्, एवं खलु। येन परिच्छिद्यते दैर्घ्यं तत्प्रमाणम् अरत्नि प्रादेशादि, अरत्नि इति उच्यते खलु। तत्र कफोणितः आरभ्य हस्तं यावत् हस्तात्मकः भागः प्रायः, अथवा 12 हस्तानाम् एकः अरत्निः भवति वा इति द्रष्टव्यं। कोशः अत्र एकवारं द्रष्टव्यः। अथवा प्रादेशः, एवं तर्जन्याः अग्रभागादारभ्य अङ्गुष्ठस्य अग्रभागं यावत् तद् विस्तार्य वयं यावन्तं भागं स्वीकुर्मः तस्य प्रादेश इति व्यवहारोऽपि भवति। अतः सः आयामः इत्युच्यते। अतः अस्य श्लोकवार्तिकस्य व्याख्यानम् एतेन कृतं। किम् ऊर्ध्वमानं किलोमानं परिमाणं तु सर्वतः आयामस्तु प्रमाणं स्यात् संख्या बाह्या तु सर्वतः। ऊर्ध्वमानम् एकः भिन्नः विषयः, उन्मानं भिन्नः विषयः, परिमाणं भिन्नः विषयः, आयामः भिन्नः विषयः, संख्या तु एतेषां सर्वेषामपि अपेक्षया भिन्ना एव भवति इति अत्र उच्यमानं वर्तते। एवं खलु। संख्याविषये कथयति। संख्या तु उक्तत्रितयापेक्षया, तृतीयं किं तृतीयम् उक्तम्? उन्मानम् उक्तं, परिमाणम् उक्तम्, अपि च आयामः च उक्तः। एवं खलु। एतत्त्रयात् भिन्ना भवति संख्या इत्युच्यते। तत्र कथयन् अस्ति संख्या तु उक्तत्रितयापेक्षया बाह्या अर्थात् भिन्ना, एकत्वद्वित्वाद् इत्यर्थः। बाह्या तदेव वार्तिके उक्तं खलु। संख्या बाह्या तु सर्वतः एतेषां त्रयाणामपि अपेक्षया भिन्ना भवति, संख्या भिन्ना भवति। संख्यायाः एतेषु अन्तर्भावः कर्तुं न शक्यते। अतः एतावद्व्याख्यानं कुतः कृतं? यतोहि तत्र आर्हादगोपुच्छसंख्या परिमाणार्थक, अत्र परिमाणशब्दे एव संख्यायाः अपि अन्तर्भावः भवति इति
तत्र भ्रमः यथा न स्यात् तस्य निवारणं स्यात् तदर्थम् अत्र नाम एषा स्पष्टता अत्र उक्ता तत्र आयामः अथवा उन्मानम् इति चिन्तयामि। आयामः परिमाणम् अपि च नैव उन्मानं परिमाणम् आयामः च एतेषां तत्र व्याख्यानम् अत्र कृतम्। संख्या तु भिन्ना एव भवति इति भाष्ये श्लोकवार्तिकम् इदं दृश्यते। अथवा वार्तिकम् अत्र तु एवमेव उक्तं तथा च वार्तिकं नाम इदं वार्तिकं भवति इति भावः। तर्हि तत्र उन्मानशब्दस्य सरलतया इतोपि कथयितुम् इच्छामि। उन्मानशब्देन उच्छ्रायः परिमाप्यते। उन्मानशब्दः उच्छ्रायार्थं तत्र उपयुज्यते। साधनानि उच्छ्रायार्थस्य परिमापनाय उपयुज्यन्ते, एवं खलु। अपि च सर्वपक्षादपि तस्य कियान् विस्तारः अस्ति इति येन माध्यमेन अस्माभिः ज्ञायते तत् परिमाणम् इत्युच्यते। दैर्घ्यं येन माध्यमेन ज्ञायते सः आयामः इत्युच्यते। यथा अरत्निः प्रादेशः इति परिमाणे प्रस्थं द्रोणः इत्यादि। अपि च तुलायाम् आरोप्य उन्मानत्वं तत्र गुञ्जामाशनिष्कसुवर्णफलादिभिः तत्र स्वीक्रियते इति अपि तत्र इत्येवम् अस्माभिः सरलतया अत्र अवगन्तुं शक्यते। परन्तु तुलायाम् उन्मानत्वं नाम उच्छ्रायं कथं स्यात् इत्यपि अस्ति खलु। तुलायामारोप्य द्रव्यगुरुत्वं येन परिचिद्यते तद् उन्मानं भवति इति स्पष्टतया उच्यते व्याख्यात्र। गुञ्जामाशनिष्कसुवर्णफलादि एते सर्वे निष्क नाम तदेव सुवर्णस्यैव मुद्राविशेषः। सुवर्णं तु साक्षात् सुवर्णं भवति एव। सुवर्णफलादि सुवर्णफल अपि तत्र फलमपि तादृशः एव कश्चन माध्यमः स्यात्। समीचीनम्। अस्तु, अत्र विशेषः नाम अयमेव संख्या एतत्त्रितयात् भिन्ना अस्ति भोः। संख्यां भवन्तः उन्माने अन्तर्भावयितुं न शक्नुवन्ति, संख्यां भवन्तः परिमाणे अन्तर्भावयितुं न शक्नुवन्ति, संख्यां भवन्तः आयामे अपि अन्तर्भावयितुं न शक्नुवन्ति। सा तु बाह्या अर्थात् सा तु भिन्ना एव वर्तते। तदेव उक्तं संख्या तु उक्तत्रितयापेक्षया बाह्या अर्थात् भिन्ना एकत्वद्वित्वात् इत्यर्थः इत्युच्यते। ततः तत्र एतस्मिन् सूत्रे अयमेव विशेषः नाम अस्य अर्थः ज्ञातः। एतेनापि अधिकारः ठकः अधिकारः एव ज्ञाप्यते। समीचीनं। तर्हि अग्रे तदेव तदर्हति इत्यतः पूर्वं प्रत्ययविशेषः न उक्तः, प्रकृतिविशेषः एव उक्तः अथवा अर्थविशेषः एव उक्तः। तर्हि तत्र ठक् प्रत्ययः भविष्यति। यदि तु कश्चन प्रत्ययः स्यात् सः तु तर्हि अपवादः ज्ञेयः, अन्यथा ठक् भविष्यति। ठञः अपवादः ठक् भविष्यति इत्यर्थः। ठकः कश्चन अपवादः यदि वक्ष्यते तत् द्रक्ष्यामः। समीचीनम्। अग्रे अत्र सूत्रमुच्यते। सूत्रं च वर्तते एवम्, अग्रिममेव साक्षात् सूत्रं वर्तते। असमासे निष्कादिभ्यः इत्यस्ति। तत्र असमासे इत्युच्यते, न समासे असमासे निष्कादिभ्यः
निष्क आदिः येषां ते निष्कादयः तेभ्यः निष्कादिभ्यः निष्कादिगणे निष्क पण पाद माश वाह द्रोण षष्टि इति इमानि पदानि भवन्ति। समीचीनं। तत्र प्रकृतसूत्रं प्रति तद् आर्हादगोपुच्छसङ्ख्या परिमाणात् ठक् इत्यस्मात् सूत्रात् ठक् इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा एतानि च एते च अधिकाराः अत्र अनुवर्तन्ते। व्याख्याता किं कथयति इति यावदिति मूले पश्यन्तु। आर्हात् इत्येतत् तेन क्रीतम् इति यावत् सप्तसूत्र्याम् अनुवर्तते। आर्हाद् इत्येतत् आर्हाद् गोपुच्छसङ्ख्यापरिमाणात् ठक् इत्यतः आर्हात् इति यद् वर्तते यस्य अर्थः कः अर्हात् अर्थात् तदर्हति इत्यत्र विद्यमानात् अर्हात् अर्ह नाम तदर्हति इति सूत्रं यावत् इति। तर्हि आर्हात् इत्येतत् तेन क्रीतम् इति खलु वर्तते। अपि च वयं जानीमः तेन क्रीतं पञ्चमाध्यायस्य प्रथमपादस्य 37 सूत्रं वर्तते। एवं खलु। तर्हि तदेव कथयति इत्येतत् तेन क्रीतम् इति यावत् 17 सूत्र्याम् अनुवर्तते इति। नाम तेन कृतम् इत्येतावत् इत्येतत् पर्यन्तम् इत्यर्थः। एवं किल। ठग् इति पूर्वसूत्रात् तदनुक्तेर्भावः मूले पश्यन्तु। निष्का नाम आर्हात् इत्यस्य अनुवर्तनम् अग्रे गच्छति इति तु उक्तमेव, परन्तु अत्र विशेषेण अर्थावगमनम् अस्माभिः किं कृतं। तदर्हति इति सूत्रं वर्तते 63तमं सूत्रं। ततः पूर्वं ठकः अधिकारः अस्ति। समीचीनम्। इत्येतदभिप्राप्य ठञधिकारमध्ये ठञोपवादः ठगधिक्रियते। समीचीनम्। इदानीम् अत्र अवधानं यस्मिन् विषये कर्तव्यं तदिदं वर्तते। किम् आर्हात् इति यद् वर्तते इति पदं नाम अर्हात् इत्येतत् तेन क्रीतम् इति यावत् 17सूत्रीया वर्तते तस्यां 17सूत्र्याम् अनुवर्तते इति। तर्हि कोऽर्थः नाम तदर्हति इत्यतः पूर्वं यावान् अवधिः अस्ति पूर्वः यावान् अवधिः अस्ति सः आर्हात् इत्यनेन खलु ज्ञाप्यते वा न वा। तर्हि तावत्पर्यन्तं ठक् इति अधिकृतः इत्युक्तं। तावत्पर्यन्तम् आर्हात् नाम तत्र 17 सूत्राणि इतोपि यानि अग्रे वर्तन्ते तत्र आर्हात् इत्यपि अनुवर्तते इति। तर्हि कोऽभिप्रायः नाम तत्र तैः 17 सूत्रैः यद्यद् वक्ष्यते अग्रे पठिष्यमाणैः 17 सूत्रैः यद्यद् वक्ष्यते तदपि तदर्हति इत्यतः पूर्वं प्रवृत्तं भविष्यति। अर्थो वा अथवा विशेषेण अर्थः एव तत्र ग्राह्यः। व्याख्याता किमपि कथयति वा पश्यामः। किमपि न उक्तवान् वा न वा इति अत्र अवधानं कर्तव्यम्। अतः 17 सूत्रं यावत् ये अर्थाः उक्ताः वर्तन्ते ते सर्वेपि आर्हीयाः अर्थाः वर्तन्ते इति समर्थव्यम्। अग्रे भविष्यन्ति अर्थाः तादृशाः अस्माभिः अग्रे पठिष्यन्ते। अपि च एषा पङ्क्तिः उत्तरोत्तरम् इतोपि स्फुटताम् अस्माकं गमिष्यति। समीचीनम्। उक्तं किं तेन क्रीतम् इत्येतत्पर्यन्तम् इत्यर्थः। तेन क्रीतं च वयं जानीमः 37 सूत्रं यावत् वर्तते अतः इतः अग्रे 17 सूत्राणि वर्तन्ते इति भावः।
तत्र आर्हात् इत्यपि अनुवर्तते। अर्थात् तत्र उक्ताः अर्थाः तदर्हति इति सूत्रं यावत् यान्ति इति भावः। अतः अयं विषयः अत्र जागरूकतया अवधारणीयः। अत्र मिथः उत्सर्गापवादेषु गभीरं चिन्तनम् अस्ति। नाम तस्य सम्बन्धं समग्रमपि स्वीकृत्य एव अस्माभिः अग्रे गन्तव्यं स्यात्। तदा एव विषयस्य स्पष्टता अत्र स्यात्, नान्यथा इति भावः। समीचीनं भवतु। कथयति पूर्वसूत्रात् तदनुवृत्तेर्द्वा अग्रे कथयति आर्हियेष्विति मूले पश्यन्तु निष्कादिभ्यः असमासे ठक् स्यात् आर्हियेषु अर्थेषु कथयति तत्र व्याख्याता कथयन् अस्ति तदर्हति इत्येतत्पर्यन्तम् अनुक्रान्तेषु तेन क्रीतम् इत्याद्यर्थेषु इत्यर्थः। नाम इतः आरभ्य तेन नाम आर्हादगोपचित्यतः आरभ्य तेन क्रीतम् इत्यतावत् पर्यन्तं ये ये अर्थाः उक्ताः वर्तन्ते ते सर्वेपि अर्थाः तदर्हति इति सूत्रं यावत् अनुक्रान्ताः भवन्ति। नाम तत्र तेपि अर्थाः तत्र गमिष्यन्ति। अतः ते सर्वेपि अर्थाः ये अस्माभिः तेन क्रीतम् इत्यतः पूर्वम् अथवा तेन क्रीतम् इति सहितं ये अर्थाः पठिष्यन्ते तेषां पञ्चदशोत्तरशततमं सूत्रं यद् वर्तते किं तदर्हति इति सूत्रं यावत् तेषाम् अर्थानाम् अधिकारः वर्तते इति भावः। अनुवर्तनं वा वर्तते कस्य आर्हात् इत्यस्य। समीचीनम्। अत्र उदाह्रियते नैष्किकम् इति। कोऽर्थः निष्केण क्रीतम् इत्यर्थः। तेन क्रीतम् इति उक्तमेव खलु। यथा योगं क्रीताद्यन्वयः क्रीताद्यर्थान्वयः। नाम अत्र एक एव अर्थः न अन्येपि अर्थाः स्युरेव। तेषाम् अत्र यथा योगम् अन्वयः अस्माभिः द्रष्टव्यः। यथा योगं नाम यथौचित्यं। समीचीनं। तर्हि निष्केण क्रीतम् इत्यस्मिन् अर्थे निष्क इति शब्दात् असमासे निष्कादिभ्यः इत्यनेन सूत्रेण ठक् प्रत्ययः भवति। अतः निष्क ठ तत्र तृतीयान्तात् निष्क इति तृतीयान्तात् ठक् भवति। टा इत्यस्य लोपः निष्क ठक् ठस्य इकादेशः निष्क इक तदनन्तरं ककारोत्तरवर्ती यः अकारः वर्तते तस्य लोपः आदिवृद्धिश्च नैष्क इक अलोपः नैष्क इक नैष्किक सुप्रत्ययः सस्य ऋत्वविसर्गे सति नैष्किकः इति रूपं सिद्धं नैव। अत्र पूर्वरूपं च विधाय नपुंसके साधनीयं वर्तते नैष्किकम्। एवं निष्को नाम स्वर्णमुद्रा विशेषः। अग्रे समासे तु ठञ्येव कथयति परमनिष्कादिशब्दादित्यर्थः इति। परमनिष्का शब्दात् तु अत्र ठञ् प्रत्ययः एव भवति इति भावः। तत्र परमनैष्किकः प्रायः उत्तरपदवृद्धिरेव अग्रे वक्ष्यते इति भाति द्रक्ष्यामः। अथवा परमनिष्कशब्दात् यदि ठञ् प्रत्ययः विधेयः तर्हि आमामाम् अग्रिमं सूत्रमेव अस्माभिः आचरेण पठिष्यते परमनैष्किकः इत्येव भविष्यति। सम्यक्। तर्हि समासे तु ठञ् एव भविष्यति। अतः असमासे निष्कादिभ्यः इत्युक्तम्। असमासे नाम समासरहितम् अखण्डं पदं यदा स्वीक्रियते केवलं निष्क इत्येव स्वीक्रियते तस्मात् तर्हि ठञ् सति तद् आदिवृद्ध्यादिकं विधाय नैष्किकम् इति रूपं सिद्धं भवति। एवं खलु। तर्हि इदानीं समासे सति परमनिष्क इत्यस्मात् शब्दात् एवं खलु परमं
परमश्चैषः निष्कश्च, निष्कशब्दः यदि पुंसि, यदि नपुंसके तर्हि तु परमं चेत् निष्कञ्च, एवं खलु। तर्हि परम निष्क इति शब्दात् ठञ् प्रत्ययः भवति। तर्हि इदानीं ठञः ङित्वात् स च ठञ् औत्सर्गिकः एव भवति, प्राग्वतेष्ठञ्, एवं खलु। ठञः ङित्वात् तद्धितेषु चामादेः इत्यनेन सूत्रेण आदिवृद्धिः प्राप्ता। आदिवृद्धिः परन्तु अत्र नापेक्षिता, अत्र उत्तरपदादिवृद्धिरेव अपेक्षिता। आदिवृद्धिः यदि स्यात् तर्हि पार्मनिष्किकः इति रूपं स्यात्। परन्तु प्रयोगः कः अपेक्षितः? परमनैष्किकः इत्येव तत्र प्रयोगः अपेक्षितः वर्तते। समीचीनम्। अतः तत्र अग्रे उच्यते, सूत्रमुच्यते, उत्तरपदादिवृद्धिविधायकं सूत्रमुच्यते। तच्च एवं परिमाणां तस्या संज्ञाषाणयोः। तत्र सूत्रे परिमाणान्तस्य इति प्रथमं पदं वर्तते, षष्ठीविभक्तेः एकवचनान्तं वर्तते। संज्ञाषाणयो अनैव द्वितीयं पदम् असंज्ञाषाणयोः इति वर्तते। परिमाणान्तस्य असंज्ञाषाणयोः इति सप्तमी विभक्तेः द्विवचनान्तं पदं भवति। तत्र परिमाणम् अन्ते यस्य सः परिमाणान्तः, तस्य परिमाणान्तस्य बहुव्रीहि समासो भवति। समीचीनम्। ततश्च संज्ञा च शाणञ्च, संज्ञाशाणे तयोः संज्ञाशाणयोः इति इतरेतरयोगद्वन्द्वसमासः अत्र भवति। न संज्ञाशाणयोः असंज्ञाशाणयोः, ततः नै तत्पुरुषः तत्पुरुषसमासोऽपि अत्र भवति। सम्यक्। इतरेतरयोगद्वन्द्वगर्भनै तत्पुरुषसमासः अत्र वर्तते। समीचीनम्। व्याख्याता कथयति, आदिवृद्धिप्रकरणे उत्तरपदस्य इत्यधिकारे इदं सूत्रम्। आदिवृद्धिप्रकरणे अपि उत्तरपदस्य इति अधिकारः उच्यते। तत्र सप्तमाध्यायस्य तृतीयपादस्य सप्तदशं किल इदं सूत्रम्। अतः तत्र तस्मिन् अधिकारे इदं सूत्रं पठितं वर्तते। कथयति, शेषपूरणेन तद्व्याचष्टे, नाम शेषपूरणेन अस्य सूत्रस्य व्याख्यानं करोति। उच्यते उत्तरपदवृद्धिः स्यादिति। मूले पश्यन्तु, उत्तरपदवृद्धिः स्यात् निदादौ, आदिशब्देन तदेव णित्वा किद्वा अन्यौ यौ द्वौ प्रत्ययौ भवतः, द्विविधौ यौ प्रत्ययौ भवतः, तौ अपि गृह्येते। नाम परिमाणान्तस्य असंज्ञाशाणयोः, नाम परिमाणान्तः शब्दः यदि असंज्ञावाचकः अशाणवाचकश्च यदि वर्तते तर्हि तस्य उत्तरपदादिवृद्धिः भवति इत्यर्थः। निदादाविति तस्य व्याख्यानं कुर्वन्नस्ति। ङिति णितिकिति चेत्यर्थः तदुक्तमेव। परमनैष्किकः इति कथयति। इदानीं परमनिष्क इति शब्दं पश्यन्तु। अत्र निष्क इति शब्दः परिमाणवाचकः, परन्तु प्रकृते संज्ञात्वम् अथवा शाणत्वं नास्ति। शाणवाचकः वा अयं शब्दः नास्ति। समीचीनम्। एवं खलु। शाणवाचकः शाणशब्दः एव अत्र गृहीतः वर्तते। संज्ञाद्वारा तु संज्ञाशब्दः अत्र गृहीष्यते तावदेव, निषेधाय। समीचीनं। तत्र प्रत्युदाहरणानि दास्यन्ते, तत्र स्पष्टीभविष्यति। परमनिष्केण, नाम परमनैष्किकः इत्यस्य विग्रहं करोति। परमनिष्केण क्रियते इत्यर्थः। कथयति, समासत्वात् ठगबहावे, नाम ठग् न भवितुमर्हति। कुतः? असमासे निष्कादिभ्यः इत्युक्तम्। अत्र तु समासः वर्तते।
अतः कथयति समासत्वाभावात् ठगभावे औत्सर्गिकष्ठञ् प्राग्वते ष्ठञ् इत्यनेन अत्र औत्सर्गिकः ठञ् एव भवति। समीचीनम्। अग्रे उच्यते स्वरे विशेषः, नाम अत्र स्वरे विशेषः वर्तते इति। यद्यपि ठगि सति अपि एवं वक्तुं शक्यते स्म, परन्तु ठञ् सति स्वरे विशेषः नाम इञत् स्वरः तत्र प्रवर्तते इति भावः। समीचीनम्। अग्रे उच्यते तर्हि परमनैष्किकः इति रूपं तु सिद्धं खलु। निष्क् इति उत्तरपदं, तस्य आदिवृद्धिः तावदेव। इकादेशः आदिवृद्धिः अलोपः। नैष्क् इक नैष्किक परमनैष्किक सुप्रत्ययः सस्य रुत्वे विसर्गे सति परमनैष्किकः इति रूपं सिद्धं भवति। अग्रे कथयति ननु निष्कादिभ्यः एव ठको विधानात्, नाम निष्कादिगणे निष्क पण पाद माश वाह द्रोण षष्ठी इत्यादयः शब्दाः खलु पठिताः। तत्र तु समस्तशब्दाः नाम समस्तपदानि तत्र तु यानि कान्यपि न सन्ति एव तस्मिन् गणे। अखण्डपदान्येव सर्वाण्यपि दृश्यन्ते, अर्थात् असमस्तपदान्येव निष्कादीनि अथवा असमस्तशब्दाः एव निष्कादयः तत्र दृश्यमानाः वर्तन्ते खलु। अतः शङ्क्यते ननु निष्कादिभ्यः एव ठको विधानात्, निष्कादिभ्यः एव ठकः विधानं कृतं वर्तते। तदन्तात् समासात् ठकः अप्रसक्तेः, तर्हि तदन्तात् समासात् ठकः प्रसक्तिः कथं वा भवितुमर्हति, न खलु भवितुमर्हति। एवं खलु, यदा निष्कादिभ्यः एव ठक् विहितः वर्तते, कथयति ठकः अप्रसक्तेः, असमासग्रहणं व्यर्थं। तर्हि असमासग्रहणं कुतः क्रियते? निष्कादिभ्यः एव ठग् विहितः, न च निष्कादिगणे समस्तपदं किमपि वर्तते, तर्हि असमासे इति पदग्रहणं कुतः? व्यर्थं खलु, तस्य किं प्रयोजनं वा न वा? इति उच्यते। अन्यद् अपि अत्र आक्षिप्यते, नाम पूर्वपक्षः उपस्थाप्यते, तस्य निरासश्च अग्रे करिष्यते। कथयति न च प्रातिपदिकग्रहणस्य प्रातिपदिकग्रहणस्य अपञ्चमाध्यायसमाप्तेः अधिकृतत्वात्, नैव आपञ्चमाध्याय अपञ्चमा इति नास्ति, मया सम्यक् न पठ्यते। अत्र सन्धिः सम्यक्तया कर्तव्यः। पुनः वदामि, शृण्वन्तु। न च प्रातिपदिकग्रहणस्य आपञ्चमाध्यायपरिसमाप्तेः अधिकृतत्वात् प्रातिपदिकविशेषणतया तदन्तविधौ समासादपि ठकः प्रसक्तिरिति वाच्यम्। प्रातिपदिकादिति आगच्छति खलु, एवं खलु। तर्हि प्रातिपदिकविशेषणतया नाम प्रातिपदिकानि कीदृशानि? निष्कादिगणे पठितानि। तर्हि प्रातिपदिकं तेषां विशेषणं सम्पद्येत, तर्हि अथवा प्रातिपदिकं विशेष्यं सम्पद्येत, पठितानि शब्दस्वरूपाणि तत्र विशेषणभूतानि स्युः। तर्हि विशेषणं तदन्तस्य संज्ञा स्यात्, स्वस्य च रूपस्य स्यात्, तेनैव तदन्तानामपि खलु ग्रहणं भविष्यति। समासादपि ठकः प्रसक्तिः भविष्यति। कथयति तदन्तविधौ समासादपि ठकः प्रसक्तिरिति वाच्यं। समासादपि ठकः प्रसक्तिः भविष्यति, अतः तद्वारणाय असमासे इति वक्तव्यम् इति खलु। तथा न वक्तव्यं। कुतः? कथयति ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति इति निषेधात्। प्रातिपदिकस्य यत्र साक्षात् ग्रहणं कृतं वर्तते तत्र तु तदन्तविधिः न भवति। इयं च परिभाषा प्रत्ययविधौ तदन्तविधेः प्रतिषेधः इत्यस्य निषेधस्य अनुवादः, तत्पूर्वमपि असकृदुक्तं। नाम प्रत्ययविधौ तु तदन्तविधेः निषेधः खलु उच्यते, अन्यथा सूत्रनटशब्दादपि फक् स्यात् वा न वा? अतः तदन्तविधिर्नास्ति इति निषेधात्। कथयति निष्कानाञ्च विशिष्य गृहीतत्वेन
ग्रहणवत्वादित्यताः अपि च विशेषेण ते गृहीताः वर्तन्ते, तत्र पठिताः वर्तन्ते। अतः ग्रहणवता प्रातिपदिकेन तदन्तविधिर्नास्ति। ते विशेषेण गणे अत्र गृहीताः वर्तन्ते, पठिताः वर्तन्ते। अतः तदन्तविधिः अत्र भवितुं नार्हति। किञ्च प्रत्ययविधौ तन्तविधेः प्रतिषेधः इत्यपि उच्यते एव खलु, वा न वा? इत्यत आह असमासग्रहणमिति। तर्हि किमर्थम् असमासग्रहणम् इति जिज्ञासा तु उपशमनं न गता खलु। अतः तदुच्यते। किम् असमासग्रहणमिति मूले पश्यन्तु। ओहो, तत्तु अग्रे गतं। ततः पूर्वं प्रत्युदाहरणानि सन्ति, तानि तु अस्माभिः न चर्चितान्येव। ओहो, अस्माभिः चिन्तितं व्याख्यात्र प्रत्युदाहरणानि वक्ष्यन्ते वा इति। भवतु, तर्हि वयम् एतत् पठित्वा पुनः प्रत्युदाहरणानि पठित्वा अग्रे आगच्छामः। असमासग्रहणमिति। असमासग्रहणं ज्ञापकं भवति इतः प्राक् तदन्तविधिः इति। असमासे निष्कादिभ्यः इति सूत्रं पश्यन्तु। विंशं सूत्रं वर्तते। ततः पूर्वं पञ्चमाध्यायस्य प्रथम पादादारभ्य इति चिन्तयामि। तदन्तविधिः भवति, तदन्तविधिः भवितुम् अर्हति। अत एव तत्र सुगव्यम् इति साध्यते। उगवादिभ्यो यत् तेन तत्र यत् प्रत्ययः भवति तदेव कथ्यते। तेन सुगव्यम् कथयति। असमासग्रहणमिति सुगव्यमिति। सु अर्थात् शोभनाः, गौः सुगौः न पूजनात् इति निषेधात्। गोरतद्धितृ इति न टच्, नाम टच् प्रत्ययः अत्र समासान्तः न भवति। न पूजनात् इति निषेधात् सुगौः इत्येव प्रयोगः भवति। कथयति उगवादिभ्यः इति गोशब्दान्ताद्यत्, नाम गोशब्दान्तात् अत्र यत् इति प्रत्ययः भवति। तर्हि गोशब्दात् तु यति सति गव्यम् इति साधितमेव अस्माभिः उगवादिभ्यो इत्यनेन, परन्तु गोशब्दान्तः यः शब्दः वर्तते सुगो, तस्मादपि यत् प्रत्ययः भविष्यति। अत्र असमासे इति ग्रहणसामर्थ्यात् तदन्तादपि इतः पूर्वं प्रत्ययविधानात्। परन्तु एतत् प्रायः तदेव पञ्चमाध्यायस्थः अयं विषयः केवलः, न तु ततः अपि प्राक्तनः। अन्यथा नडादिभ्यः फग् इत्यादिषु नडान्तेभ्यः अपि फग् भविष्यति यदि आरम्भादेव अत्र वयं अत्र चिन्तयामः। किं नाम इतः प्राक्, मूले उक्तं खलु, ज्ञापकं भवति। इतः प्राक् तदन्तविधिः, नाम इतः प्राक् नाम कुतः आरभ्य इति चेत् समर्थानां प्रथमाद् वा इत्यतः आरभ्य न, पञ्चमाध्यायस्य प्रथमसूत्रात् अथवा द्वितीयसूत्रादारभ्य इति अत्र चिन्तनीयं सम्यक्। उग्वादिभ्यः इति गोशब्दान्ताद् यत् इत्युक्तं समीचीनं। मध्ये प्रत्युदाहरणानि दत्तानि, तद् एतेन न स्पृष्टानि, अतः तानि अपि एकवारम् अस्माभिः द्रष्टव्यानि सन्ति। समीचीनम्। अस्तु, अग्रिमः विषयः व्याख्यात्रा प्रवेशितः प्रत्युदाहरणानि त्यक्त्वा। अतः भ्रमवशात् अहमपि प्रविष्टः अत्र। वयम् अस्तु, एकं प्रत्युदाहरणम् अधुना द्रष्टुं शक्नुमः गतसूत्रस्य। कस्य? परिमाणान्तस्या संज्ञाषाणयोः। तत्र उक्तं किम्? असंज्ञा इति किं? पञ्चकपालाः परिमाणम् अस्य पाञ्चकपालिकम् इति कथयति। तदस्य परिमाणम् इति ठञ्, तदस्य परिमाणम् इति ठञ् प्रत्ययः भवति। कस्मात्? पञ्चकपालशब्दात्। ठञः इकादेशः आदिवृद्धिः पाञ्चकपालिकमिति भवति। अत्र संज्ञा एषा वर्तते इति कृत्वा उत्तरपदादिवृद्धिः न भवति, अपि तु पूर्वपदादिवृद्धिरेव भवति इति भावः। एकमेव प्रत्युदाहरणमासीत् खलु। अस्तु, तर्हि तु क्लेशः नास्ति। तच्च अस्माभिः अधुना वा दृष्टं, परन्तु दृष्टं सम्यक्। यवापूप्यम् इति उदाहरणम् अग्रिमे पाठे साधयिष्यामः। अद्य तावत् अस्य पाठस्य अत्रैव उपसंहरणं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु आर्ह्यप्रकरणस्यास्य अथवा ठञधिकारप्रकरणस्यास्य
प्रथमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।